अद्वयपरमार्था आर्यमञ्जुश्रीनामसङ्गीतिः। ॐ नमो बुद्धाय। ॐ नमो धर्माय। ॐ नमो संघाय। अध्येषणा। ॐ नमः श्रीमहामञ्जुनाथाय। अथ वज्रधरश्रीमान् दुर्दान्तदमकः परः त्रिलोकविजयी वीरो गुह्यराट्कुलिशेश्वरः विबुद्धपुण्डरीकाक्षः प्रोत्फुल्लकमलाननः प्रोल्लालयन् वज्रवरं स्वकरेण मुहुर्मुहुः भ्रुकुटीतरङ्गप्रमुखैः अनन्तैर्वज्रपाणिभिः दुर्दान्तदमकैर्वीरैः वीरभीभत्सरूपिभिः उल्लालयद्भिः स्वकरैः प्रस्फुरद्वज्रकोटिभिः प्रज्ञोपायमहाकरुणा जगदर्थकरैः परैः हृष्टतुष्टाशयैर्मुदितैः क्रोधविग्रहरूपिभिः बुद्धकृत्यकरैर्नाथैः सार्धं प्रणतविग्रहैः प्रणम्यनाथं सम्बुद्धं भगवन्तं तथागतं कृताञ्जलिपुटो भूत्वा इदमाहस्थितोऽग्रतः। मद्धिताय ममार्थाय अनुकम्पाय मे विभो मायाजालाभिसम्बोधे यथालाभी भवाम्यहम्। अज्ञानपङ्कमग्नानां क्लेशव्याकुलचेतसां हिताय सर्वसत्त्वानाम् अनुत्तरफलाप्तये प्रकाशयतु सम्बुद्धो भगवान् शास्ता जगद्गुरुः महासमयतत्त्वज्ञ इन्द्रियाशयवित्परः। भगवन् ज्ञानकायस्य महोष्णीषस्य गीष्पतेः मञ्जुश्रीज्ञानसत्त्वस्य ज्ञानमूर्ते स्वयंभुवः गम्भीरार्थामुदारार्थां महार्थाम् असमां शिवाम् आदिमध्यान्तकल्याणीं नामसङ्गीतिमुत्तमां यातीतैर्भाषिता बुद्धैः भाषिष्यन्ते ह्यनागताः प्रत्युत्पन्नाश्च सम्बुद्धा यां भाषन्ते पुनः पुनः। मायाजाले महातन्त्रे या चास्मिन् सम्प्रगीयते महावज्रधरैर्हृष्टैः अमेयैर्मन्त्रधारिभिः। अहं चैनां धारयिष्याम्या निर्याणादृढाशयः यथा भवाम्यहं नाथ सर्वसम्बुद्धगुह्यधृक्। प्रकाशयिष्ये सत्त्वानां यथाशयविशेषतः। अशेषक्लेशनाशाय अशेषाज्ञानहानये। एवमध्येष्य गुह्येन्द्रो वज्रपाणिस्तथागतं कृताञ्जलिपुटो भूत्वा प्रह्वकायस्थितोऽग्रतः। इति अध्येषणाज्ञानगाथाः 16। अथ शाक्यमुनिर्भगवान् सम्बुद्धो द्विपदोत्तमः निर्णमय्यायतां स्फीतां स्वजिह्वां स्वमुखाच्छुभां स्मितं सन्दर्श्य लोकानाम् अपायत्रयशोधनं त्रिलोकाभासकरणं चतुर्मारारिशासनं त्रिलोकमापूरयन्त्या ब्राह्म्या मधुरया गिरा प्रत्यभाषत गुह्येन्द्रं वज्रपाणिं महाबलं। साधु वज्रधरः श्रीमान् साधु ते वज्रपाणये यस्त्वं जगद्धितार्थाय महाकरुणयान्वितः। महार्थां नाम सङ्गीतिं पवित्रामघनाशिनीं मञ्जुश्रीज्ञानकायस्य मत्तः श्रोतुं समुद्यतः। तत्साधु देशयाम्येषः अहं ते गुह्यकाधिप। शृणु त्वमेकाग्रमनास्तु तत्साधु भगवन्निति। इति प्रतिवचनज्ञानगाथाः 6। अथ शाक्यमुनिर्भगवान् सकलं मन्त्रकुलं महत् मन्त्रविद्याधरकुलं व्यवलोक्यकुलत्रयं लोकलोकोत्तरकुलं लोकालोककुलं महत् महामुद्राकुलं चाग्र्यं महोष्णीषकुलं महत्। इति षट्कुलावलोकनज्ञानगाथे 2। इमां षण्मन्त्रराजानं संयुक्तामद्वयोदयाम् अनुत्पादधर्मिणीं गाथां भाषते स्म गिरां पतेः। अ आ इ ई उ ऊ ए ऐ ओ औ अं अः स्थितो हृदि ज्ञानमूर्तिरहं बुद्धो बुद्धानां त्र्यध्ववर्तिनाम्। ॐ वज्रतीक्ष्णदुःखच्छेद प्रज्ञाज्ञानमूर्तये ज्ञानकायवागीश्वर अरपचनाय ते नमः। इति मायाजालाभिसम्बोधिक्रमगाथास्तिस्रः। तद्यथा भगवान् बुद्धः सम्बुद्धोकारसम्भवः अकारः सर्ववर्णाग्र्यो महार्धः परमाक्षरः महाप्राणो ह्यनुत्पादो वागुदाहारवर्जितः सर्वाभिलापहेत्वग्र्यः सर्ववाक्सुप्रभास्वरः महामहामहारागः सर्वसत्त्वरतिङ्करः। महामहमहाद्वेषः सर्वक्लेशमहारिपुः। महामहमहामोहो मूढधीर्मोहसूदनः। महामहमहाक्रोधो महाक्रोधरिपुर्महान्। महामहमहालोभः सर्वलोभनिषूदनः। महाकामो महासौख्यो महामोदो महारतिः। महारूपो महाकायो महावर्णो महावपुः। महानामा महोदारो महाविपुलमण्डलः। महाप्रज्ञायुधधरो महाक्लेशाङ्कुशोऽग्रणीः। महायशा महाकीर्तिः महाज्योतिर्महाद्युतिः। महामायाधरो विद्वान् महामायार्थसाधकः। महामायारतिरतो महामायेन्द्रजालिकः। महादानपतिः श्रेष्ठो महाशीलधरोऽग्रणीः। महाक्षान्तिधरो धीरो महावीर्यपराक्रमः। महाध्यानसमाधिस्थो महाप्रज्ञाशरीरधृक्। महाबलो महोपायः प्रणिधिर्ज्ञानसागरः। महामैत्रीमयो मेयो महाकारुणिकोऽग्रधीः। महाप्राज्ञो महाधीमान् महोपायो महाकृतिः। महाऋद्धिबलोपेतो महावेगो महाजवः। महर्धिको महेशाख्यो महाबलपराक्रमः। महाभवाद्रिसम्भेत्ता महावज्रधरो घनः। महाक्रूरो महारौद्रो महाभयभयङ्करः। महाविद्योत्तमो नाथो महामन्त्रोत्तमो गुरुः। महायाननयारूढो महायाननयोत्तमः। इति वज्रधातुमण्डलज्ञानगाथाश्चतुर्दश। महावैरोचनो बुद्धो महामौनी महामुनिः। महामन्त्रनयोद्भूतो महामन्त्रनयात्मकः। दशपारमिताप्राप्तो दशपारमिताश्रयः। दशपारमिताशुद्धिः दशपारमितानयः। दशभूमीश्वरो नाथो दशभूमिप्रतिष्ठितः। दशज्ञानविशुद्धात्मा दशज्ञानविशुद्धदृक्। दशाकारो दशार्थार्थो मुनीन्द्रो दशबलो विभुः। अशेषविश्वार्थकरो दशाकारवशी महान्। अनादिर्निष्प्रपञ्चात्मा शुद्धात्मा तथतात्मकः। भूतवादी यथावादी तथाकारी अनन्यवाक्। अद्वयोद्वयवादी च भूतकोटिव्यवस्थितः। नैरात्म्यसिंहनिर्नादी कुतीर्थ्यमृगभीकरः। सर्वत्र गोमोघगतिः। तथागतमनोजवः। जिनो जितारिर्विजयी चक्रवर्ती महाबलः। गणमुख्यो गणाचार्यो गणेशो गणपतिर्वशी। महानुभावो धौरेयो अनन्यनेयो महानयः। वागीशो वाक्पतिर्वाग्मी वाचस्पतिरनन्तगीः। सत्यवाक् सत्यवादी च चतुस्सत्योपदेशकः। अवैवर्तिको ह्यनागामी खड्गः प्रत्येकनायकः। नानानिर्याणनिर्यातो महाभूतैककारणः। अर्हन् क्षीणास्रवो भिक्षुः वीतरागो जितेन्द्रियः। क्षेमप्राप्तो भयप्राप्तः शीतीभूतो ह्यनाविलः। विद्याचरणसम्पन्नः सुगतो लोकवित्परः। निर्ममो निरहङ्कारः सत्यद्वयनयस्थितः। संसारपारकोटिस्थ कृतकृत्यस्थलस्थितः। कैवल्यज्ञाननिष्ठ्यूतः प्रज्ञाशस्त्रो विदारणः। सद्धर्मो धर्मराट् भास्वान् लोकालोककरः परः। धर्मेश्वरो धर्मराजः श्रेयो मार्गोपदेशकः। सिद्धार्थसिद्धसङ्कल्पः सर्वसङ्कल्पवर्जितः। निर्विकल्पोऽक्षयो धातुः धर्मधातुः परो व्ययः। पुण्यवान् पुण्यसंभारो ज्ञानं ज्ञानाकरं महत्। ज्ञानवान् सदसंज्ञानी सम्भारद्वयसम्भृतः। शाश्वतो विश्वराड्योगी ध्यानं ध्येयो धियां पतिः। प्रत्यात्मवेद्यो ह्यचलः परमाद्यस्त्रिकायधृक्। पञ्चकायात्मको बुद्धः पञ्चज्ञानात्मको विभुः। पञ्चबुद्धात्ममुकुटः पञ्चचक्षुरसङ्गधृक्। जनकः सर्वबुद्धानां बुद्धपुत्रः परोवरः। प्रज्ञाभवोद्भवो योनिः धर्मयोनिर्भवान्तकृत्। घनैकसारो वज्रात्मा सद्यो जातो जगत्पतिः। गगनोद्भवः स्वयंभूः प्रज्ञाज्ञानानलो महान्। वैरोचनो महादीप्तिः ज्ञानज्योतिर्विरोचनः। जगत्प्रदीपो ज्ञानोल्को महातेजाः प्रभास्वरः। विद्याराजोऽग्रमन्त्रेशो मन्त्रराजो महार्थकृत्। महोष्णीषोद्भुतोष्णीषो विश्वदर्शी वियत्पतिः। सर्वबुद्धात्मभावाग्र्यो जगदानन्दलोचनः। विश्वरूपी विधाता च पूज्यो मान्यो महर्षिः। कुलत्रयधरो मन्त्री महासमयमन्त्रधृक्। रत्नत्रयधरश्रेष्ठः त्रियानोत्तमदेशकः। अमोघपाशो विजयी वज्रपाशो महाग्रहः। वज्राङ्कुशो महापाशः वज्रभैरवभीकरः। इति सुविशुद्धधर्मधातुज्ञानगाथाः पादोनपञ्चविंशतिः। क्रोधराट् षण्मुखो भीमः षण्नेत्रषड्भुजो बली। दंष्ट्राकरालः कङ्कालो हलाहलशताननः। यमान्तको विघ्नराजो वज्रवेगो भयङ्करः। विघुष्टवज्रो हृद्वज्रो मायावज्रो महोदरः। कुलिशेषो वज्रयोनिः वज्रमण्डो नभोपमः। अचलैकजटाटोपो गजचर्मपटार्धधृक्। हाहाकारो महाघोरो हीहीकारो भयानकः। अट्टहासो महाहासो वज्रहासो महारवः। वज्रसत्त्वो महासत्त्वो वज्रराजो महासुखः। वज्रचण्डो महामोदो वज्रहुङ्कारहुङ्कृतिः। वज्रबाणायुधधरो वज्रखड्गो निकृन्तनः। विश्ववज्रधरो वज्री एकवज्री रणञ्जः। वज्रज्वालाकरालाक्षो वज्रज्वालाशिरोरुहः। वज्रावेशो महावेशः शताक्षो वज्रलोचनः। वज्ररोमाङ्कुरतनुः वज्ररोमैकविग्रहः। वज्रकोटिनखारम्भो वज्रसारघनच्छविः। वज्रमालाधरः श्रीमान् वज्राभरणभूषितः। हाहाट्टहासो निर्घोषो वज्रघोषः षडक्षरः। मञ्जुघोषो महानादः त्रैलोक्यैकरवो महान्। आकाशधातुपर्यन्त घोषो घोषवतां वरः। इति आदर्शज्ञानगाथाः पादेन सार्धं 10। तथता भूतनैरात्म्य भूतकोटिरनक्षरः। शून्यतावादिवृषभो गम्भीरोदारगर्जनः। धर्मशङ्खो महाशब्दो धर्मगण्डी महारणः। अप्रतिष्ठितनिर्वाणो दशदिग्धर्मदुन्दुभिः। अरूपो रूपवानग्र्यो नानारूपो मनोमयः। सर्वरूपावभासश्रीः अशेषप्रतिबिम्बधृक्। अप्रधृष्यो महेशाख्यः त्रैधातुकमहेश्वरः। समुच्छ्रितार्यमार्गस्थो धर्मकेतुर्महोदयः। त्रैलोक्यैककुमाराङ्गः स्थविरो वृद्धः प्रजापतिः। 32 लक्षणधरः कान्तस्त्रैलोक्यसुन्दरः। लोकज्ञानगुणाचार्यो लोकाचार्यो विशारदः। नाथस्त्राता त्रिलोकाप्तः शरणं तायनुत्तरः। गगनाभोगसम्भोगः सर्वज्ञज्ञानसागरः। अविद्याण्डकोशसम्भेत्ता भवपञ्जरदारणः। शमिताशेषसङ्क्लेशः संसारार्णवपारगः। ज्ञानाभिषेकमुकुटः सम्यक् सम्बुद्धभूषणः। त्रिदुःखदुःखगशमनः स्त्र्यन्तोऽनन्तस्त्रिमुक्तिगः। सर्वावरणनिर्मुक्त आकाशसमताङ्गतः। सर्वक्लेशमलातीतः त्र्यध्वानध्वगतिं गतः। सर्वसत्त्वमहानागो गुणशेखरशेखरः। सर्वोपधिविनिर्मुक्तो व्योमवर्मनि सुस्थितः। महाचिन्तामणिधरः सर्वरत्नोत्तमो विभुः। महाकल्पतरुस्फीतो महाभद्रघटोत्तमः। सर्वसत्त्वार्थकृत्कर्ता हितैषी सत्त्ववत्सलः। शुभाशुभज्ञः कालज्ञः समयज्ञः समयी विभुः। सत्त्वेन्द्रियज्ञो वेलज्ञो विमुक्तित्रयकोविदः। गुणी गुणज्ञो धर्मज्ञः प्रशस्तो मङ्गलोदयः। सर्वमङ्गलमाङ्गल्यः कीर्तिर्लक्ष्मीर्यशःशुभः। महोत्सवो महाश्वासो महानन्दो महारतिः। सत्कारः सत्कृतिर्भूतिः प्रमोदश्रीर्यशस्पतिः। वरेण्यो वरदः श्रेष्ठः शरण्यः शरणोत्तमः। महाभयारिः प्रवरो निःशेषभयनाशनः। शिखी शिखण्डी जटिलो जटी मौण्डी किरीटिमान्। पञ्चाननः पञ्चशिखः पञ्चचीरकशेखरः। महाव्रतधरो मौञ्जी ब्रह्मचारी व्रतोत्तमः। महातपास्तपोनिष्ठः स्नातको गौतमोऽग्रणीः। ब्रह्मविद्ब्राह्मणो ब्रह्मा ब्रह्मनिर्वाणमाप्तवान्। मुक्तिमोक्षो विमोक्षाङ्गो विमुक्तिशान्तता शिवः। निर्वाणं निर्वृतिः शान्तिः श्रेयो निर्याणमन्तकः। सुखदुःखान्तकृन्निष्ठा वैराग्यमुपधिक्षयः। अजयोऽनुपमो व्यक्तो निराभासो निरञ्जनः। निष्कलः सर्वगो व्यापी सूक्ष्मो बीजमनास्रवः। अरजो विरजो विमलो वान्तदोषो निरामयः। सुप्रबुद्धो विबुद्धात्मा सर्वज्ञः सर्ववित्परः। विज्ञानधर्मतातीतो ज्ञानमद्वयरूपधृक्। निर्विकल्पो निराभोगः त्र्यध्वसम्बुद्धकार्यकृत्। अनादिनिधनो बुद्ध आदिबुद्धो निरन्वयः। ज्ञानैकचक्षुरमलो ज्ञानमूर्तिस्तथागतः। वागीश्वरो महावादी वादिराड्वादिपुङ्गवः। वदतां वरो वरिष्ठो वादिसिंहो पराजितः। समन्तदर्शी प्रामोद्यः तेजोमाली सुदर्शनः। श्रीवत्सः सुप्रभो दीप्तिः भाभासुरकरद्युतिः। महाभिषग्वरश्रेष्ठः शल्यहर्ता निरुत्तरः। अशेषभैषज्यतरुः क्लेशव्याधिमहारिपुः। त्रैलोक्यतिलकः कान्तः श्रीमान् नक्षत्रमण्डलः। दशदिग्व्योमपर्यन्तो धर्मध्वजमहोच्छ्रयः। जगच्छत्रैकविपुलो मैत्रीकरुणमण्डलः। पद्मनृत्येश्वरः श्रीमान् रत्नच्छत्रो महाविभुः। सर्वबुद्धमहाराजः सर्वबुद्धात्मभावधृक्। सर्वबुद्धमहायोगः सर्वबुद्धैकशासनः। वज्ररत्नाभिषेकश्रीः सर्वरत्नाधिपेश्वरः। सर्वलोकेश्वरपतिः सर्ववज्रधराधिपः। सर्वबुद्धमहाचित्तः सर्वबुद्धमनोगतिः। सर्वबुद्धमहाकायः सर्वबुद्धसरस्वती। वज्रसूर्यमहालोको वज्रेन्दुविमलप्रभः। विरागादिमहारागो विश्ववर्णोज्ज्वलप्रभः। सम्बुद्धवज्रपर्यङ्को बुद्धसङ्गीतिधर्मधृक्। बुद्धपद्मोद्भवः श्रीमान् सर्वज्ञज्ञानकोशधृक्। विश्वमायाधरो राजा बुद्धविद्याधरो महान्। वज्रतीक्ष्णो महाखड्गो विशुद्धः परमाक्षरः। दुःखच्छेदमहायानो वज्रधर्ममहायुधः। जिनजिग्वज्रगाम्भीर्यो वज्रबुद्धिर्यथार्थवित्। सर्वपारमितापूरी सर्वभूमिविभूषणः। विशुद्धधर्मनैरात्म्यः सम्यग्ज्ञानेन्दुहृत्प्रभः। मायाजालमहोद्योगः सर्वतन्त्राधिपः परः। अशेषवज्रपर्यङ्को निःशेषज्ञानकायधृक्। समन्तभद्रः सुमतिः क्षितिगर्भो जगद्धृतिः। सर्वबुद्धमहागर्भो विश्वनिर्माणचक्रधृक्। सर्वभावस्वभावाग्र्यः सर्वभावस्वभावधृक्। अनुत्पादधर्माविश्वार्थः सर्वधर्मस्वभावधृक्। एकक्षणमहाप्राज्ञः सर्वधर्मावबोधदृक्। सर्वधर्माभिसमयो भूतान्तमुनिरग्रधीः। स्तिमितः सुप्रसन्नात्मा सम्यक् सम्बुद्धबोधिदृक्। प्रत्यक्षः सर्वबुद्धानां ज्ञानार्चिः सुप्रभास्वरः। इति प्रत्यवेक्षणज्ञानगाथाः 42। इष्टार्थसाधकः परः सर्वापायविशोधकः। सर्वसत्त्वोत्तमो नाथः सर्वसत्त्वप्रमोचकः। क्लेशसङ्ग्रामशूरैकः अज्ञानरिपुदर्पः। धीशृङ्गारधरः श्रीमान् वीरभीभत्सरूपधृक्। बाहुदण्डशताक्षेप पदनिक्षेपनर्तनः। श्रीमच्छतभुजाभोग गगनाभोगनर्तनः। एकपादतलाक्रान्त महीमण्डतले स्थितः। ब्रह्माण्डशिखराक्रान्त पादाङ्गुष्ठनखे स्थितः। एकार्थोद्वयधर्मार्थः परमार्थो विनश्वरः। नानाविज्ञप्तिरूपार्थः चित्तविज्ञानसन्ततिः। अशेषभावार्थरतिः शून्यतारतिरग्रधीः। भवरागाद्यतीतश्च भवत्रयमहारतिः। शुद्धशुभ्राभ्रधवलः शरच्चन्द्रांशुसुप्रभः। बालार्कमण्डलच्छायो महारागनखप्रभः। इन्द्रनीलाग्रसच्चीरो महानीलकचाग्रधृक्। महामणिमयूखश्रीः बुद्धनिर्वाणभूषणः। लोकधातुशताकम्पी ऋद्धिपादमहाक्रमः। महास्मृतिधरस्तत्त्वः चतुस्मृतिसमाधिराट्। बोध्यङ्गकुसुमामोदः तथागतगुणोदधिः। अष्टाङ्गमार्गनयवित् सम्यक्सम्बुद्धमार्गवित्। सर्वसत्त्वमहासङ्गो निस्सङ्गो गगनोपमः। सर्वसत्त्वमनोजातः सर्वसत्त्वमनोजवः। सर्वसत्त्वेन्द्रियार्थज्ञः सर्वसत्त्वमनोहरः। पञ्चस्कन्धार्थतत्त्वज्ञः पञ्चस्कन्धविशुद्धदृक्। सर्वनिर्याणकोटिस्थः सर्वनिर्याणकोविदः। सर्वनिर्याणमार्गस्थः सर्वनिर्याणदेशकः। द्वादशाङ्गभवोत्खातो द्वादशाकारशुद्धधृक्। चतुस्सत्यनयाकारः अष्टज्ञानावबोधधृक्। द्वादशाकारसत्यार्थः षोडशाकारतत्त्ववित्। विंशत्याकारसम्बोधिः विबुद्धः सर्ववित्परः। अमेयबुद्धनिर्माण कायकोटिविभावकः। सर्वक्षणाभिसमयः सर्वचित्तक्षणार्थवित्। नानायाननयोपाय जगदर्थविभावकः। यानत्रितयनिर्यात एकयानफले स्थितः। क्लेशधातुविशुद्धात्मा कर्मधातुक्षयङ्करः। ओघोदधिसमुत्तीर्णो योगकान्तारनिःसृतः। क्लेशोपक्लेशसङ्क्लेश सुप्रहीणसवासनः। प्रज्ञोपायमहाकरुणा अमोघजगदर्थकृत्। सर्वसंज्ञाप्रहीणार्थो विज्ञानार्थो निरोधदृक्। सर्वसत्त्वमनोविषयः सर्वसत्त्वमनोगतिः। सर्वसत्त्वमनोऽन्तस्थः तच्चित्तसमताङ्गतः। सर्वसत्त्वमनोह्लादी सर्वसत्त्वमनोरतिः। सिद्धान्तो विभ्रमापेतः सर्वभ्रान्तिविवर्जितः। निस्सन्दिग्धमतिस्त्र्यर्थः सर्वार्धस्त्रिगुणात्मकः। पञ्चस्कन्धार्थस्त्रिकालः सर्वक्षणविभावकः। एकक्षणाभिसम्बुद्धः सर्वबुद्धस्वभावधृक्। अनङ्गकायः कायाग्र्यः कायकोटिविभावकः। अशेषरूपसन्दर्शी रत्नकेतुर्महामणिः। इति समताज्ञानगाथाश्चतुर्विंशतिः। सर्वसम्बुद्धबोधव्यो बुद्धबोधिरनुत्तरः। अनक्षरो मन्त्रयोनिः महामन्त्रकुलत्रयः। सर्वमन्त्रार्थजनको महाबिन्दुरनक्षरः। पञ्चाक्षरो महाशून्यो बिन्दुशून्योऽनन्तकः। सर्वज्ञः षडक्षरः। सर्वाकारो निराकारः षोडशार्धार्धबिन्दुधृक्। अकलः कलनातीतः चतुर्धध्यानकोटिधृक्। सर्वध्यानकलाभिज्ञः समाधिकुलगोत्रवित्। समाधिकायः कायाग्र्यः सर्वसम्भोगकायराट्। निर्माणकायः कायाग्र्यो बुद्धनिर्माणवंशधृक्। दशदिग्विश्वनिर्माणो यथावज्जगदर्थकृत्। देवातिदेवो देवेन्द्रः सुरेन्द्रो दानवाधिपः। अमरेन्द्रः सुरगुरुः प्रमथः प्रमथेश्वरः। उत्तीर्णभवकान्तार एकः शास्ता जगद्गुरुः। प्रख्यातदशदिग्लोको धर्मदानपतिर्महान्। मैत्रीसन्नाहसन्नद्धः करुणावर्मवर्मितः। प्रज्ञाखड्गो धनुर्बाणः क्लेशाज्ञानरणञ्जहः। मारारिर्मारजिद्वीरः चतुर्मारभयान्तकृत्। सर्वमारचमूजेता सम्बुद्धो लोकनायकः। वन्द्यः पूज्योऽभिवाद्यश्च माननीयश्च नित्यशः। अर्चनीयतमो मान्यो नमस्यः परमो गुरुः। त्रैलोक्यैकक्रमगतिः व्योमपर्यन्तविक्रमः। त्रैविद्यश्रोत्रियः पूतः षडभिज्ञः षडनुस्मृतिः। बोधिसत्त्वो महासत्त्वो लोकातीतो महर्धिकः। प्रज्ञापारमितानिष्ठः प्रज्ञातत्त्वत्वमागतः। आत्मवित्परवित्सर्वः सर्वीयो ह्यग्रपुद्गलः। सर्वोपमामतिक्रान्तो ज्ञेयो ज्ञानाधिपः परः। धर्मदानपतिः श्रेष्ठः चतुर्मुद्रार्धदेशकः। पर्युपास्यतमो जगतां निर्याणत्रययायिनां। परमार्थविशुद्धश्रीः त्रैलोक्यसुभगो महान्। सर्वसम्पत्करः श्रीमान् मञ्जुश्रीः श्रीमतां वरः। इति कृत्यानुष्ठानज्ञानगाथाः 15। नमस्ते वरद वज्राग्र्य भूतकोटे नमोऽस्तु ते। नमस्ते शून्यतागर्भ बुद्धबोधे नमोऽस्तु ते। बुद्धराग नमस्तेऽस्तु बुद्धकाम नमो नमः। बुद्धप्रीते नमस्तुभ्यं। बुद्धमोद नमो नमः। बुद्धस्मित नमस्तुभ्यं। बुद्धहास नमो नमः। बुद्धवाच नमस्तुभ्यं। बुद्धभाव नमो नमः। अभवोद्भव नमस्तुभ्यं। नमस्ते बुद्धसम्भव। गगनोद्भव नमस्तुभ्यं। नमस्ते ज्ञानसम्भव। मायाजाल नमस्तुभ्यं। नमस्ते बुद्धनाटक। नमस्ते सर्वसर्वेभ्यो। ज्ञानकाय नमोऽस्तु ते। इति पञ्चतथागतस्तुतिज्ञानगाथाः 5। ॐ सर्वधर्माभावस्वभाव विशुद्धवज्र अ आ अं अः प्रकृतिपरिशुद्धाः सर्वधर्माः यदुत सर्वतथागतज्ञानकायस्य मञ्जुश्रीपरिशुद्धिताम् उपादायेति। अ आह सर्वतथागतहृदय हर हर ॐ हूं ह्रीं भगवन् ज्ञानमूर्ति वागीश्वर महावाच सर्वधर्मगगनामल सुपरिशुद्धधर्मधातुज्ञानगर्भ आह। इति मन्त्रविन्यासः। अथ वज्रधर श्रीमान् हृष्टतुष्टः कृताञ्जलिः प्रणम्य नाथं सम्बुद्धं भगवन्तं तथागतम्। अन्यैश्च बहुभिर्नाथैः गुह्येन्द्रैर्वज्रपाणिभिः ससार्धं क्रोधराजानैः प्रोवाचोच्चैरिदं वचः। अनुमोदामहे नाथ साधु साधु सुभाषितं कृतोऽस्माकं महानर्थः सम्यक् सम्बोधिप्रापकः। जगतश्चाप्यनाथस्य विमुक्तिफलकाङ्क्षिणः श्रेयो मार्गो विशुद्धोऽयं मायाजालनयोदितः। गम्भीरोदारवैपुल्यो महार्थो जगदर्थकृत्। बुद्धानां विषयो ह्येष सम्यक् सम्बुद्धभाषितः। इति उपसंहारगाथाः 5। आर्यमायाजालषोडशसाहस्रिकान् महायोगतन्त्रान्तः पातिसमाधिजालपटलात् भगवता श्रीशाक्यमुनिना भाषिता भगवतो मञ्जुश्रीज्ञानसत्त्वस्याद्वयपरमार्थानामसङ्गीतिः परिसमाप्ता। ये धर्मा हेतुप्रभवा हेतुं तेषां तथागतो ह्यवदत्। तेषां च यो निरोध एवं वादि महाश्रमणः।